रम्भस्य पुत्रो महिषासुरप्राक् तीव्रैस्तपोभिर्द्रुहिणात् प्रसन्नात् अबध्यतां पुम्बिरवाप्यधृष्टो न मे मृतिः स्यादिति च व्यचिन्तित् स चिक्षुराध्यैरसुरैः समेतः शक्रादिदेवान् युधि पद्मजं च रुद्रं च विष्णुं च विजित्य नाके वसन् बलाद् यज्ञहविर्जहार चिरं भृशं दैत्यनिपीडितास्ते देवा समं पद्मजशङ्कराभ्यां हरिं समेत्यासुरदौष्ट्यमुचुः त्वां संस्मरन् देवी मुरारिराह सुरा वयं तेन रणेति घोरे पराजिता दैत्यवरो बलिष्ठः मत्तो भृशं पुम्बिरवध्यभावान् ननः स्त्रियो युद्धविचक्षणाश्च तेजोभिरेका भवतीह नश्चेत् सैवासुरान् भीमबलान् निहन्ता यथा भवत्येतदरं तथैव सम्प्रार्थयामोऽवतु नो महेशी एवं हरौ वक्तरि पद्मजातात् तेजोभवत् राजसरक्तवर्णं शिवादभूत् तामसरौप्यवर्णं नीलप्रभं सात्विकमच्युताच्च तेजांस्य भुवन् विविधानि शक्र मुकामरेभ्यो मिषतो किलस्य संयोगदस्त्यान्यचिरेण मातः स्त्रीरूपमष्टादशहस्तमापुः तत्तु त्वमासि शुभदे महालक्ष्म्याख्या जगन्मोहन मोहनांगी त्वं ह्येव भक्ताभयदानदक्षा भक्तद्रुहां भीतिकरी च देवी सद्यस्त्वमुच्चैश्चकृषेट्टहासं सुरा प्रहृष्टा वसुधा च कंपे चुक्षोभसिन्धुर्गिरयो विचेलुर्दैत्यश्च मत्तो महिषश्चुकोप त्वां सुन्दरीं चारमुखात् स दैत्यो विज्ञाय कामी विससर्जदूतं स चेश्वरीं दैत्यगुणान् प्रवक्ता त्वां नेतु कामो विफलोद्यमोऽभूत् प्रलोभनैस्त्वामत देवशक्तिं ज्ञात्वापि वाक्यैरनुनेतु कामः एकैकशक् प्रेषयति स्म दूतान् त्वां कामिनीं कर्तुमिमेन शेकुः अवेहि मां पुच्छविषाणहीनं भारं वहन्तं महिषं द्विपादं हिंसन्ति मां स्वार्तिजनास्त्वमेव रक्षाकरी मे शुभदे नमस्ते।